सर्वसायी सर्वसायीश पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। श्री साई सर्वसायीश पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोसाई उत्तिष्ठ सुगुणाकृते। उत्तिष्ठ सुजनानन्द त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ गोसाई उत्तिष्ठ सुगुणाकृते। उत्तिष्ठ सुजनानन्द त्रैलोक्यं मङ्गलं कुरु। आनन्दरूपकरुणाकर विश्वकर्तः सन्तापदुःखभववारधिभद्रसेतो। हे विघ्नमृत्युदलनामृतसौख्यसिन्धो श्री साईनाथ तदिदं तव सुप्रभातम्। दाम्पत्यसौख्यविविधाभ्युदयप्रदान दारिद्र्यशोकभयनाशकदीनबन्धो चान्दोर्करादिसुजनावनभक्तरक्ष श्री शिर्डिपट्टन विभो तव सुप्रभातम्। दीनातिघोरविपिनोज्ज्वलवीतिहोत्र भक्तावनीरुह वसन्त तपोनिधान भूतेश दीनजनबान्धन साई राम श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। गोदावरी तटविहार समाधिनिष्ठ साधुस्वरूप सकलार्ति विभञ्जकाय स्वाधिष्ठ चक्र परिपोषित शक्तिमूर्ते श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। त्वं ब्रह्म विष्णु परमेश्वर रूपधारी त्वं सृष्टि संस्थितलयात्मक कार्यहेतुः त्वं निर्गुणात्मक गुणात्मक भासमानः श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। स्फोटादिरोगहर दुस्तर पापनाश सम्पूर्ण काम रघुवीर पुरन्दरात्मन् संसार बन्ध भयनाशक सार्वभौम श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। बालार्ककोटिरुचिभासुर दिव्यमूर्ति बूटी गृहान्तर विराजित कृष्णमूर्ते दीनावन प्रथित प्राभव भाग्यशील श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। सिद्ध्यष्टलाभ गुरु भक्ति गुरु प्रभाव वेङ्कूसदेव चरणामृतपान दीक्ष सर्वाधिरोग विनिवारण दक्षमूर्ति श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। वेदान्त सूर्य किरणोज्ज्वल साईनाथ वेदान्त वेद्य हृदयान्तर वैभव श्री मुग्धस्मिताञ्चित मनोज्ञ मुखेन्दुबिम्ब श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। हे देव देव महिमान्वित शिर्डिनाथ श्रीरामकृष्ण विविधात्मक वासुदेव सर्वज्ञ सर्वजन पोषक हे दयाळो श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। पूर्णस्वरूप पुरुषोत्तम ब्रह्मनिष्ठ कन्दर्पकोटिशत सुन्दर दिव्यमूर्ते मन्दस्मितस्फुरित मुग्ध मुखारविन्द श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। कल्याण साधन कला कलित भ्रावतापत्रयादि भयभञ्जन पापनाघ्रे आद्यन्त मध्यरहिताखिल विश्वरूप श्री शिर्डि वाक्पति। विभो तव सुप्रभातम्। साईश शिष्य परमाणुवरण्य देव गुर्रप्प भक्ति परिपालक शान्तमूर्ते ज्ञानाम्बुधे गुणनिधे विबुधादिसेव्य श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। ज्ञानप्रसादक तव स्तवन नराणां संवर्णितं दिशति वाञ्छित सिद्धिवृद्धिम् सम्पत्सुपुत्रकरणं विजयप्रदानम् श्री शिर्डि वाक्पति विभो तव सुप्रभातम्। प्रतिग्रामसमुद्भूतं द्वारकामायि वासिनं भक्ताभीष्टप्रदं देवं सायिनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमोघ्नं तं सायिनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं सायिनाथं नमामि तम्। साक्षात्कारं च यो लेभे स्वात्मा रामो गुरोर्मुखात् निर्ममं मनुगात्रं च सायिनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वपापः प्रणश्यन्ति सायिनाथं नमामि तम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धानिहर्तारं सायिनाथं नमाम्यहम्। धनधान्यं दरिद्राण्यः समदृष्टेन पश्यति करुणासागरं देवं सायिनाथं नमाम्यहम्। समाधिस्थोऽपि यो भक्ता नवतीर्था सतम् अचिन्त्य महिमानन्तं सायिनाथं नमामि तम्। समाधिस्थोऽपि यो भक्ता नवतीर्था सतम् अचिन्त्य महिमानन्तं सायिनाथं नमामि तम्। श्रियधीराय कल्याणनिधये निधयेर्धिनां श्री शिर्डि सुनिवासाय श्री बाबाय मङ्गलम्। श्रियधीराय कल्याणनिधये निधयेर्धिनां श्री शिर्डि सुनिवासाय श्री बाबाय मङ्गलम्। देवेन्द्र विभुमालोक सुद्रूपि भ्रमचक्षुडी चक्षुडी सर्वलोकानां श्री बाबाय मङ्गलम्। श्री शिर्डिवास देवेश मङ्गलाभरणाङ्घ्रिये मङ्गलं निवासाय श्री बाबाय मङ्गलम्। सर्वावयव सौन्दर्य सम्पदा सर्वचेतसा सदा सम्मोहनायास्तु श्री बाबाय मङ्गलम्। नित्याय निरवध्याय सत्यानन्द चिदात्मने सर्वान्तरात्मने श्रीमन् श्री बाबाय मङ्गलम्। स्वतः सर्वविधे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय श्री बाबाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय श्री बाबाय मङ्गलम्। आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्तामृतरूपाय श्री बाबाय मङ्गलम्। प्रायस्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमन् श्री बाबाय मङ्गलम्। दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं श्री बाबाय मङ्गलम्। सद्भूषाम्बरहेतीनां सुषमावहमूर्तये। सर्वार्तिशमनायास्तु श्रीबाबाय मङ्गलम्। श्री शिरिडी शनिरक्ताय स्वामि सत्कृपराय रमया रममाणाय श्रीबाबाय मङ्गलम्। श्रीमद्भोत्सकवीन्द्रेण घनमानसवासिने सर्वलोकनिवासाय श्रीबाबाय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूजिताचार्यैः सत्कृतायास्तु मङ्गलम्। ॐ श्री साईनाथाय नमः। ॐ श्री साईनाथ।